ॐ नमो भगवते भो सुदर्शन दुष्टदारिद्र्यं दुरितं हन हन जहि जहि पापं मथ मथ मम आरोग्यं कुरु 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 ठः ठः ह्रीं ह्रीं ह्रूं ह्रूं ॐ सहस्रार हुं फट् स्वाहा। ॐ त्रैलोक्याभयकर्ता त्वमाज्ञापय जनार्दन सर्वदुःखानि रक्षांसि क्षयं नय च सत्वरं प्राच्यां रक्ष प्रतीच्यां च दक्षिणोत्तरयोस्तथा रक्षां कुरुतु सर्वत्र नृसिंहस्य स्वजगणैः। श्रीमहावैष्णव रक्ष दुष्टान् हन हन फट् स्वाहा। ॐ सहस्रादित्यसङ्काशं सहस्रवदनं परं सहस्रादो सहस्रारं प्रपद्येऽहं सुदर्शनं हरस्तं हारकेयूर मुकुटाङ्गन्धभूषणं भूषणोद्भासिताङ्गं च प्रपद्येऽहं सुदर्शनं। सहस्राकारं सहितं मन्त्रं जपतां शत्रुनिग्रहं सर्वदोषस्थहन्तारं प्रपद्येऽहं सुदर्शनं। रणत्किङ्केन जालेन रक्षसघ्नं महाद्भुतं व्याप्तकेशं विरूपाक्षं प्रपद्येऽहं सुदर्शनं। हुङ्कारं भैरवं भीमं प्रपन्नार्तिहरं प्रभुं धनधान्यप्रदातारं प्रपद्येऽहं सुदर्शनं। फट्कारन्तनिर्देशं महामन्त्रेण संयुतं शिवं प्रसन्नं वक्त्रं च प्रपद्येऽहं सुदर्शनम्। एते षड्भिः स्तुतो देवो भगवान् श्रीसुदर्शनः रक्षां करोतु सर्वत्र सर्वत्र विजये भवेत्। सर्वस्मिन् वैष्णवे धर्मे प्रीतिं वर्धयतां सदा सर्वविघ्नान् समद्दोषान् विनाशायतु सत्वरम्। ब्रह्मादिदेवमुनिवन्दितपादपद्मं चक्रादिषोडशभुजं ज्वलनं प्रकाशं नानाविधाभरणभूषितचारुगात्रं चक्रादिदेवमनिशं हृदि भावयामि। शङ्खं चक्रं गदाब्जे शरिमिमशितं यशाच्चापाशाङ्कशाब्जान् बिभ्राणं वज्रखेयं हलमुसललसत् कुण्डलमक्रदंष्ट्रं ज्वालाकेशं त्रिनेत्रं ज्वलदलनिभं हारकेयूरभूधं ध्याये षट्कोणसंस्थितसकलरिपु जनप्राणसंहारचक्रम्। ॐ नमो भगवते महासुदर्शनाय महोग्राय महाचक्राय महामन्त्र महावीर महातेजो भयङ्कराय सर्वदुष्टभयङ्कराय शत्रून् ग्रस ग्रस भक्ष भक्ष परमन्त्रान् ग्रस ग्रस भक्ष भक्ष परतन्त्रान् ग्रस ग्रस भक्ष भक्ष परविद्यां ग्रस ग्रस भक्ष भक्ष दैत्यान् ग्रस ग्रस भक्ष भक्ष परशक्तिं ग्रस ग्रस भक्ष भक्ष मूढान् ग्रहान् ग्रस ग्रस भक्ष भक्ष दैत्यदानवराक्षसान् ग्रस ग्रस भक्ष भक्ष गन्धर्वयक्षभूतप्रेतपिशाचान् ब्रह्मराक्षसादीन् ग्रहान् ग्रस ग्रस भक्ष भक्ष दह दह मर्दय मर्दय छिन्दी छिन्दी भिन्दी भिन्दी खादय खादय कालय कालय कुरु कुरु। हुं फट् स्वाहा। श्रीचक्राय सुदर्शनाय स्वाहा। भूम्यां चरन्तरिक्षे च पार्श्वतः पृष्ठतोऽग्रतः रक्षां करोतु भगवान् विश्वरूपी जनार्दनः। यथा विष्णो स्मृते सद्यसंक्षययान्ति पातकं तथैव सकलं दुःखं प्रशाम्यतु सुदर्शनः। इदं वरमं पवित्रं वै सर्वथा भयनाशनं सर्वाभीष्टप्रदं सद्य सर्वरोगनिवारणं सर्वरोगनिवारणम्। ॐ नम इति। ॐ नमो भगवते भो भो सुदर्शन दुष्टदारिद्र्यं दुरितं हन हन जहि जहि पापं मथ मथ मम आरोग्यं कुरु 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 ठः ठः ह्रीं ह्रीं ह्रूं ह्रूं ॐ सहस्रार हुं फट् स्वाहा। ॐ त्रैलोक्याभयकर्ता त्वमाज्ञापय जनार्दन सर्वदुःखानि रक्षांसि क्षयं नय च सत्वरं प्राच्यां रक्ष प्रतीच्यां च दक्षिणोत्तरयोस्तथा रक्षां कुरुतु सर्वत्र नृसिंहस्य स्वजगणैः। श्रीमहावैष्णव रक्ष दुष्टान् हन हन फट् स्वाहा। ॐ सहस्रादित्यसङ्काशं सहस्रवदनं परं सहस्रादो सहस्रारं प्रपद्येऽहं सुदर्शनं हरस्तं हारकेयूर मुकुटाङ्गन्धभूषणं भूषणोद्भासिताङ्गं च प्रपद्येऽहं सुदर्शनं सहस्राकारं सहितं मन्त्रं जपतां शत्रुनिग्रहं सर्वदोषस्थहन्तारं प्रपद्येऽहं सुदर्शनं रणत्किङ्केन जालेन रक्षसघ्नं महाद्भुतं व्याप्तकेशं विरूपाक्षं प्रपद्येऽहं सुदर्शनं हुङ्कारं भैरवं भीमं प्रपन्नार्तिहरं प्रभुं धनधान्यप्रदातारं प्रपद्येऽहं सुदर्शनं फट्कारन्तनिर्देशं महामन्त्रेण संयुतं शिवं प्रसन्नं वक्त्रं च प्रपद्येऽहं सुदर्शनम्। एते षड्भिः स्तुतो देवो भगवान् श्रीसुदर्शनः रक्षां करोतु सर्वत्र सर्वत्र विजयी भवेत्। सर्वस्मिन् वैष्णवे धर्मे प्रीतिं वर्धयतां सदा सर्वविघ्नान् समद्दोषान् विनाशायतु सत्वरम्। ब्रह्मादिदेवमुनिवन्दितपादपद्मं चक्रादिषोडशभुजं ज्वलनं प्रकाशं नानाविधाभरणभूषितचारुगात्रं चक्रादिदेवमनिशं हृदि भावयामि। शङ्खं चक्रं गदाब्जे शरिमिमशितं यशाच्चापाशाङ्कशाब्जान् बिभ्राणं वज्रखेयं हलमुसललसत् कुण्डलमक्रदंष्ट्रं ज्वालाकेशं त्रिनेत्रं ज्वलदलनिभं हारकेयूरभूधं ध्याये षट्कोणसंस्थितसकलरिपु जनप्राणसंहारचक्रम्। ॐ नमो भगवते महासुदर्शनाय महोग्राय महाचक्राय महामन्त्र महावीर महातेजो भयङ्कराय सर्वदुष्टभयङ्कराय शत्रून् ग्रस ग्रस भक्ष भक्ष परमन्त्रान् ग्रस ग्रस। भक्ष भक्ष परतन्त्रान् ग्रस ग्रस भक्ष भक्ष परविद्यां ग्रस ग्रस भक्ष भक्ष दैत्यान् ग्रस ग्रस भक्ष भक्ष परशक्तिं ग्रस ग्रस भक्ष भक्ष मूढान् ग्रहान् ग्रस ग्रस भक्ष भक्ष दैत्यदानवराक्षसान् ग्रस ग्रस भक्ष भक्ष गन्धर्वयक्षभूतप्रेतपिशाचान् ब्रह्मराक्षसादीन् ग्रहान् ग्रस ग्रस भक्ष भक्ष दह दह मर्दय मर्दय छिन्दी छिन्दी भिन्दी भिन्दी खादय खादय कालय कालय कुरु कुरु हुं फट् स्वाहा। श्रीचक्राय सुदर्शनाय स्वाहा। भूम्यां चरन्तरिक्षे च पार्श्वतः पृष्ठतोऽग्रतः रक्षां करोतु भगवान् विश्वरूपी जनार्दनः। यथा विष्णो स्मृते सद्यसंक्षययान्ति पातकं तथैव सकलं दुःखं प्रशाम्यतु सुदर्शनः। इदं वरमं पवित्रं वै सर्वथा भयनाशनं सर्वाभीष्टप्रदं सद्य सर्वरोगनिवारणं सर्वरोगनिवारणम्। ॐ नमः इति। ॐ नमो भगवते भो भो सुदर्शन दुष्टदारिद्र्यं दुरितं हन हन जहि जहि पापं मथ मथ मम आरोग्यं कुरु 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 ठः ठः ह्रीं ह्रीं ह्रूं ह्रूं ॐ सहस्रार हुं फट् स्वाहा। ॐ त्रैलोक्याभयकर्ता त्वमाज्ञापय जनार्दन सर्वदुःखानि रक्षांसि क्षयं नय च सत्वरं प्राच्यां रक्ष प्रतीच्यां च दक्षिणोत्तरयोस्तथा रक्षां कुरुतु सर्वत्र नृसिंहस्य स्वजगणैः। श्रीमहावैष्णव रक्ष दुष्टान् हन हन फट् स्वाहा। ॐ सहस्रादित्यसङ्काशं सहस्रवदनं परं सहस्रादो सहस्रारं प्रपद्येऽहं सुदर्शनं हरस्तं हारकेयूर मुकुटाङ्गन्धभूषणं भूषणोद्भासिताङ्गं च प्रपद्येऽहं सुदर्शनं सहस्राकारं सहितं मन्त्रं जपतां शत्रुनिग्रहं सर्वदोषस्थहन्तारं प्रपद्येऽहं सुदर्शनं रणत्किङ्केन जालेन रक्षसघ्नं महाद्भुतं व्याप्तकेशं विरूपाक्षं प्रपद्येऽहं सुदर्शनं हुङ्कारं भैरवं भीमं प्रपन्नार्तिहरं प्रभुं धनधान्यप्रदातारं प्रपद्येऽहं सुदर्शनं फट्कारन्तनिर्देशं महामन्त्रेण संयुतं शिवं प्रसन्नं वक्त्रं च प्रपद्येऽहं सुदर्शनम्। एते षड्भिः स्तुतो देवो भगवान् श्रीसुदर्शनः रक्षां करोतु सर्वत्र सर्वत्र विजयी भवेत्। सर्वस्मिन् वैष्णवे धर्मे प्रीतिं वर्धयतां सदा सर्वविघ्नान् समद्दोषान् विनाशायतु सत्वरम्। ब्रह्मादिदेवमुनिवन्दितपादपद्मं चक्रादिषोडशभुजं ज्वलनं प्रकाशं नानाविधाभरणभूषितचारुगात्रं चक्रादिदेवमनिशं हृदि भावयामि। शङ्खं चक्रं गदाब्जे शरिमिमशितं यशाच्चापाशाङ्कशाब्जान् बिभ्राणं वज्रखेयं हलमुसललसत् कुण्डलमक्रदंष्ट्रं ज्वालाकेशं त्रिनेत्रं ज्वलदलनिभं हारकेयूरभूधं ध्याये षट्कोणसंस्थितसकलरिपु जनप्राणसंहारचक्रम्। ॐ नमो भगवते महासुदर्शनाय महोग्राय महाचक्राय महामन्त्र महावीर महातेजो भयङ्कराय सर्वदुष्टभयङ्कराय शत्रून् ग्रस ग्रस भक्ष भक्ष परमन्त्रान् ग्रस ग्रस भक्ष भक्ष परतन्त्रान् ग्रस ग्रस भक्ष भक्ष परविद्यां ग्रस ग्रस भक्ष भक्ष दैत्यान् ग्रस ग्रस भक्ष भक्ष परशक्तिं ग्रस ग्रस भक्ष भक्ष मूढान् ग्रहान् ग्रस ग्रस भक्ष भक्ष दैत्यदानवराक्षसान् ग्रस ग्रस भक्ष भक्ष गन्धर्वयक्षभूतप्रेतपिशाचान् ब्रह्मराक्षसादीन् ग्रहान् ग्रस ग्रस भक्ष भक्ष दह दह मर्दय मर्दय छिन्दी छिन्दी भिन्दी भिन्दी खादय खादय कालय कालय कुरु कुरु हुं फट् स्वाहा। श्रीचक्राय सुदर्शनाय स्वाहा। भूम्यां चरन्तरिक्षे च पार्श्वतः पृष्ठतोऽग्रतः रक्षां करोतु भगवान् विश्वरूपी जनार्दनः। यथा विष्णो स्मृते सद्यसंक्षययान्ति पातकं तथैव सकलं दुःखं प्रशाम्यतु सुदर्शनः। इदं वरमं पवित्रं वै सर्वथा भयनाशनं सर्वाभीष्टप्रदं सद्य सर्वरोगनिवारणं सर्वरोगनिवारणम्। ॐ नम इति। ॐ नमो भगवते भो भो सुदर्शन दुष्टदारिद्र्यं दुरितं हन हन जहि जहि पापं मथ मथ मम आरोग्यं कुरु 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 ठः ठः ह्रीं ह्रीं ह्रूं ह्रूं ॐ सहस्रार हुं फट् स्वाहा। ॐ त्रैलोक्याभयकर्ता त्वमाज्ञापय जनार्दन सर्वदुःखानि रक्षांसि क्षयं नय च सत्वरं प्राच्यां रक्ष प्रतीच्यां च दक्षिणोत्तरयोस्तथा रक्षां कुरुतु सर्वत्र नृसिंहस्य स्वजगणैः। श्रीमहावैष्णवरक्ष दुष्टान् हन हन फट् स्वाहा। ॐ सहस्रादित्यसङ्काशं सहस्रवदनं परं सहस्रादो सहस्रारं प्रपद्येऽहं सुदर्शनं हरस्तं हारकेयूर मुकुटाङ्गन्धभूषणं भूषणोद्भासिताङ्गं च प्रपद्येऽहं सुदर्शनं सहस्राकारं सहितं मन्त्रं जपतां शत्रुनिग्रहं सर्वदोषस्थहन्तारं प्रपद्येऽहं सुदर्शनं रणत्किङ्केन जालेन रक्षसघ्नं महाद्भुतं व्याप्तकेशं विरूपाक्षं प्रपद्येऽहं सुदर्शनं हुङ्कारं भैरवं भीमं प्रपन्नार्तिहरं प्रभुं धनधान्यप्रदातारं प्रपद्येऽहं सुदर्शनं फट्कारन्तनिर्देशं महामन्त्रेण संयुतं शिवं प्रसन्नं वक्त्रं च प्रपद्येऽहं सुदर्शनम्। एते षड्भिः स्तुतो देवो भगवान् श्रीसुदर्शनः रक्षां करोतु सर्वत्र सर्वत्र विजयी भवेत्। सर्वस्मिन् वैष्णवे धर्मे प्रीतिं वर्धयतां सदा। सर्वविघ्नान् समद्दोषान् विनाशायतु सत्वरम्। ब्रह्मादिदेवमुनिवन्दितपादपद्मं चक्रादिषोडशभुजं ज्वलनं प्रकाशं नानाविधाभरणभूषितचारुगात्रं चक्रादिदेवमनिशं हृदि भावयामि। शङ्खं चक्रं गदाब्जे शरिमिमशितं यशाच्चापाशाङ्कशाब्जान् बिभ्राणं वज्रखेयं हलमुसललसत् कुण्डलमक्रदंष्ट्रं ज्वालाकेशं त्रिनेत्रं ज्वलदलनिभं हारकेयूरभूधं ध्याये षट्कोणसंस्थितसकलरिपु जनप्राणसंहारचक्रम्। ॐ नमो भगवते महासुदर्शनाय महोग्राय महाचक्राय महामन्त्र महावीर महातेजो भयङ्कराय सर्वदुष्टभयङ्कराय शत्रून् ग्रस ग्रस भक्ष भक्ष परमन्त्रान् ग्रस ग्रस भक्ष भक्ष परतन्त्रान् ग्रस ग्रस भक्ष भक्ष परविद्यां ग्रस ग्रस भक्ष भक्ष दैत्यान् ग्रस ग्रस भक्ष भक्ष परशक्तिं ग्रस ग्रस भक्ष भक्ष मूढान् ग्रहान् ग्रस ग्रस भक्ष भक्ष दैत्यदानवराक्षसान् ग्रस ग्रस भक्ष भक्ष गन्धर्वयक्षभूतप्रेतपिशाचान् ब्रह्मराक्षसादीन् ग्रहान् ग्रस ग्रस भक्ष भक्ष दह दह मर्दय मर्दय छिन्दी छिन्दी भिन्दी भिन्दी खादय खादय कालय कालय कुरु कुरु हुं फट् स्वाहा। श्रीचक्राय सुदर्शनाय स्वाहा। भूम्यां चरन्तरिक्षे च पार्श्वतः पृष्ठतोऽग्रतः रक्षां करोतु भगवान् विश्वरूपी जनार्दनः। यथा विष्णो स्मृते सद्यसंक्षययान्ति पातकं तथैव सकलं दुःखं प्रशाम्यतु सुदर्शनः। इदं वरमं पवित्रं वै सर्वथा भयनाशनं सर्वाभीष्टप्रदं सद्य सर्वरोगनिवारणं सर्वरोगनिवारणम्। ॐ नम इति। ॐ नमो भगवते भो भो सुदर्शन दुष्टदारिद्र्यं दुरितं हन हन जहि जहि पापं मथ मथ मम आरोग्यं कुरु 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 ठः ठः ह्रीं ह्रीं ह्रूं ह्रूं ॐ सहस्रार हुं फट् स्वाहा। ॐ त्रैलोक्याभयकर्ता त्वमाज्ञापय जनार्दन सर्वदुःखानि रक्षांसि क्षयं नय च सत्वरं प्राच्यां रक्ष प्रतीच्यां च दक्षिणोत्तरयोस्तथा रक्षां कुरुतु सर्वत्र नृसिंहस्य स्वजगणैः। श्रीमहावैष्णव रक्ष दुष्टान् हन हन फट् स्वाहा। ॐ सहस्रादित्यसङ्काशं सहस्रवदनं परं सहस्रादो सहस्रारं प्रपद्येऽहं सुदर्शनं हरस्तं हारकेयूर मुकुटाङ्गन्धभूषणं भूषणोद्भासिताङ्गं च प्रपद्येऽहं सुदर्शनं सहस्राकारं सहितं मन्त्रं जपतां शत्रुनिग्रहं सर्वदोषस्थहन्तारं प्रपद्येऽहं सुदर्शनं। रणत्किङ्केन जालेन रक्षसघ्नं महाद्भुतं। व्याप्तकेशं विरूपाक्षं प्रपद्येऽहं सुदर्शनम्। हुङ्कारं भैरवं भीमं प्रपन्नार्तिहरं प्रभुं। धनधान्यप्रदातारं प्रपद्येऽहं सुदर्शनम्। फट्कारन्तनिर्देशं महामन्त्रेण संयुतं। शिवं प्रसन्नं वक्त्रं च प्रपद्येऽहं सुदर्शनम्। एते षड्भिः स्तुतो देवो भगवान् श्रीसुदर्शनः। रक्षां करोतु सर्वत्र सर्वत्र विजये भवेत्। सर्वस्मिन् वैष्णवे धर्मे प्रीतिं वर्धयतां सदा। सर्वविघ्नान् समद्दोषान् विनाशायतु सत्वरम्। ब्रह्मादिदेवमुनिवन्दितपादपद्मं चक्रादिषोडशभुजं ज्वलनं प्रकाशं। नानाविधाभरणभूषितचारुगात्रं चक्रादिदेवमनिशं हृदि भावयामि। शङ्खं चक्रं गदाब्जे शरिमिमशितं यशाच्चापाशाङ्कशाब्जान्। बिभ्राणं वज्रखेयं हलमुसललसत् कुण्डलमक्रदंष्ट्रं। ज्वालाकेशं त्रिनेत्रं ज्वलदलनिभं हारकेयूरभूधं। ध्याये षट्कोणसंस्थितसकलरिपु जनप्राणसंहारचक्रम्। ॐ नमो भगवते महासुदर्शनाय महोग्राय महाचक्राय महामन्त्र महावीर महातेजो भयङ्कराय सर्वदुष्टभयङ्कराय शत्रून् ग्रस ग्रस भक्ष भक्ष परमन्त्रान् ग्रस ग्रस भक्ष भक्ष परतन्त्रान् ग्रस ग्रस भक्ष भक्ष परविद्यां ग्रस ग्रस भक्ष भक्ष दैत्यान् ग्रस ग्रस भक्ष भक्ष परशक्तिं ग्रस ग्रस भक्ष भक्ष मूढान् ग्रहान् ग्रस ग्रस भक्ष भक्ष दैत्यदानवराक्षसान् ग्रस ग्रस भक्ष भक्ष गन्धर्वयक्षभूतप्रेतपिशाचान् ब्रह्मराक्षसादीन् ग्रहान् ग्रस ग्रस भक्ष भक्ष दह दह मर्दय मर्दय छिन्दी छिन्दी भिन्दी भिन्दी खादय खादय कालय कालय कुरु कुरु हुं फट् स्वाहा। श्रीचक्राय सुदर्शनाय स्वाहा। भूम्यां चरन्तरिक्षे च पार्श्वतः पृष्ठतोऽग्रतः रक्षां करोतु भगवान् विश्वरूपी जनार्दनः। यथा विष्णु स्मृते सद्यसंक्षययान्ति पातकं तथैव सकलं दुःखं प्रशाम्यतु सुदर्शनः। इदं वरमं पवित्रं वै सर्वथा भयनाशनं सर्वाभीष्टप्रदं सद्य सर्वरोगनिवारणं सर्वरोगनिवारणम्। ॐ नम इति। ॐ नमो भगवते भो भो सुदर्शन दुष्टदारिद्र्यं दुरितं हन हन जहि जहि पापं मथ मथ मम आरोग्यं कुरु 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 ठः ठः ह्रीं ह्रीं ह्रूं ह्रूं ॐ सहस्रार हुं फट् स्वाहा। ॐ त्रैलोक्याभयकर्ता त्वमाज्ञापय जनार्दन सर्वदुःखानि रक्षांसि क्षयं नय च सत्वरं प्राच्यां रक्ष प्रतीच्यां च दक्षिणोत्तरयोस्तथा रक्षां करोतु सर्वत्र नृसिंहस्य स्वजगणैः। श्रीमहावैष्णव रक्ष दुष्टान् हन हन फट् स्वाहा। ॐ सहस्रादित्यसङ्काशं सहस्रवदनं परं सहस्रादो सहस्रारं प्रपद्येऽहं सुदर्शनं। हरस्तं हारकेयूर मुकुटाङ्गन्धभूषणं भूषणोद्भासिताङ्गं च प्रपद्येऽहं सुदर्शनं। सहस्राकारं सहितं मन्त्रं जपतां शत्रुनिग्रहं सर्वदोषस्थहन्तारं प्रपद्येऽहं सुदर्शनं। रणत्किङ्केन जालेन रक्षसघ्नं महाद्भुतं व्याप्तकेशं विरूपाक्षं प्रपद्येऽहं सुदर्शनं। हुङ्कारं भैरवं भीमं प्रपन्नार्तिहरं प्रभुं धनधान्यप्रदातारं प्रपद्येऽहं सुदर्शनं। फट्कारन्तनिर्देशं महामन्त्रेण संयुतं शिवं प्रसन्नं वक्त्रं च प्रपद्येऽहं सुदर्शनं। एते षड्भिः स्तुतो देवो भगवान् श्रीसुदर्शनः रक्षां करोतु सर्वत्र सर्वत्र विजये भवेत्। सर्वस्मिन् वैष्णवे धर्मे प्रीतिं वर्धयतां सदा। सर्वविघ्नान् समद्दोषान् विनाशायतु सत्वरम्। ब्रह्मादिदेवमुनिवन्दितपादपद्मं चक्रादिषोडशभुजं ज्वलनं प्रकाशं नानाविधाभरणभूषितचारुगात्रं चक्रादिदेवमनिशं हृदि भावयामि। शङ्खं चक्रं गदाब्जे शरिमिमशितं यशाच्चापाशाङ्कशाब्जान् बिभ्राणं वज्रखेयं हलमुसललसत् कुण्डलमक्रदंष्ट्रं ज्वालाकेशं त्रिनेत्रं ज्वलदलनिभं हारकेयूरभूधं ध्याये षट्कोणसंस्थितसकलरिपु जनप्राणसंहारचक्रम्। ॐ नमो भगवते महासुदर्शनाय महोग्राय महाचक्राय महामन्त्र महावीर महातेजो भयङ्कराय सर्वदुष्टभयङ्कराय शत्रून् ग्रस ग्रस भक्ष भक्ष परमन्त्रान् ग्रस ग्रस भक्ष भक्ष परतन्त्रान् ग्रस ग्रस भक्ष भक्ष परविद्यां ग्रस ग्रस भक्ष भक्ष दैत्यान् ग्रस ग्रस भक्ष भक्ष परशक्तिं ग्रस ग्रस भक्ष भक्ष मूढान् ग्रहान् ग्रस ग्रस भक्ष भक्ष दैत्यदानवराक्षसान् ग्रस ग्रस भक्ष भक्ष गन्धर्वयक्षभूतप्रेतपिशाचान् ब्रह्मराक्षसादीन् ग्रहान् ग्रस ग्रस भक्ष भक्ष दह दह मर्दय मर्दय छिन्दी छिन्दी भिन्दी भिन्दी खादय खादय कालय कालय कुरु कुरु हुं फट् स्वाहा। श्रीचक्राय सुदर्शनाय स्वाहा। भूम्यां चरन्तरिक्षे च पार्श्वतः पृष्ठतोऽग्रतः रक्षां करोतु भगवान् विश्वरूपी जनार्दनः। यथा विष्णो स्मृते सद्यसंक्षययान्ति पातकं तथैव सकलं दुःखं प्रशाम्यतु सुदर्शनः। इदं वरमं पवित्रं वै सर्वथा भयनाशनं सर्वाभीष्टप्रदं सद्य सर्वरोगनिवारणं सर्वरोगनिवारणम्। ॐ नम इति। ॐ नमो भगवते भो भो सुदर्शन दुष्टदारिद्र्यं दुरितं हन हन जहि जहि पापं मथ मथ। मम आरोग्यं कुरु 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 ठः ठः ह्रीं ह्रीं ह्रूं ह्रूं ॐ सहस्रार हुं फट् स्वाहा। ॐ त्रैलोक्याभयकर्ता त्वमाज्ञापय जनार्दन सर्वदुःखानि रक्षांसि क्षयं नय च सत्वरं प्राच्यां रक्ष प्रतीच्यां च दक्षिणोत्तरयोस्तथा रक्षां कुरुतु सर्वत्र नृसिंहस्य स्वजगणैः। श्रीमहावैष्णव रक्ष दुष्टान् हन हन फट् स्वाहा। ॐ सहस्रादित्यसङ्काशं सहस्रवदनं परं सहस्रादो सहस्रारं प्रपद्येऽहं सुदर्शनं हरस्तं हारकेयूर मुकुटाङ्गन्धभूषणं भूषणोद्भासिताङ्गं च प्रपद्येऽहं सुदर्शनं सहस्राकारं सहितं मन्त्रं जपतां शत्रुनिग्रहं सर्वदोषस्थहन्तारं प्रपद्येऽहं सुदर्शनं रणत्किङ्केन जालेन रक्षसघ्नं महाद्भुतं व्याप्तकेशं विरूपाक्षं प्रपद्येऽहं सुदर्शनं हुङ्कारं भैरवं भीमं प्रपन्नार्तिहरं प्रभुं धनधान्यप्रदातारं प्रपद्येऽहं सुदर्शनं फट्कारन्तनिर्देशं महामन्त्रेण संयुतं शिवं प्रसन्नं वक्त्रं च प्रपद्येऽहं सुदर्शनम्। एते षड्भिः स्तुतो देवो भगवान् श्रीसुदर्शनः रक्षां करोतु सर्वत्र सर्वत्र विजये भवेत्। सर्वस्मिन् वैष्णवे धर्मे प्रीतिं वर्धयतां सदा सर्वविघ्नान् समद्दोषान् विनाशायतु सत्वरम्। ब्रह्मादिदेवमुनिवन्दितपादपद्मं चक्रादिषोडशभुजं ज्वलनं प्रकाशं नानाविधाभरणभूषितचारुगात्रं चक्रादिदेवमनिशं हृदि भावयामि। शङ्खं चक्रं गदाब्जे शरिमिमशितं यशाच्चापाशाङ्कशाब्जान् बिभ्राणं वज्रखेयं हलमुसललसत् कुण्डलमक्रदंष्ट्रं ज्वालाकेशं त्रिनेत्रं ज्वलदलनिभं हारकेयूरभूधं ध्याये षट्कोणसंस्थितसकलरिपु जनप्राणसंहारचक्रम्। ॐ नमो भगवते महासुदर्शनाय महोग्राय महाचक्राय महामन्त्र महावीर महातेजो भयङ्कराय सर्वदुष्टभयङ्कराय शत्रून् ग्रस ग्रस भक्ष भक्ष परमन्त्रान् ग्रस ग्रस भक्ष भक्ष परतन्त्रान् ग्रस ग्रस भक्ष भक्ष परविद्यां ग्रस ग्रस भक्ष भक्ष दैत्यान् ग्रस ग्रस भक्ष भक्ष परशक्तिं ग्रस ग्रस भक्ष भक्ष मूढान् ग्रहान् ग्रस ग्रस भक्ष भक्ष दैत्यदानवराक्षसान् ग्रस ग्रस भक्ष भक्ष गन्धर्वयक्षभूतप्रेतपिशाचान् ब्रह्मराक्षसादीन् ग्रहान् ग्रस ग्रस भक्ष भक्ष दह दह मर्दय मर्दय छिन्दी छिन्दी भिन्दी भिन्दी खादय खादय कालय कालय कुरु कुरु हुं फट् स्वाहा। श्रीचक्राय सुदर्शनाय स्वाहा। भूम्यां चरन्तरिक्षे च पार्श्वतः पृष्ठतोऽग्रतः। रक्षां करोतु भगवान् विश्वरूपी जनार्दनः। यथा विष्णु स्मृते सद्यसंक्षययान्ति पातकं तथैव सकलं दुःखं प्रशाम्यतु सुदर्शनः। इदं वरमं पवित्रं वै सर्वथा भयनाशनं सर्वाभीष्टप्रदं सद्य सर्वरोगनिवारणं सर्वरोगनिवारणम्। ॐ नम इति। ॐ नमो भगवते भो भो सुदर्शन दुष्टदारिद्र्यं दुरितं हन हन जहि जहि पापं मथ मथ मम आरोग्यं कुरु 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 ठः ठः ह्रीं ह्रीं ह्रूं ह्रूं ॐ सहस्रार हुं फट् स्वाहा। ॐ त्रैलोक्याभयकर्ता त्वमाज्ञापय जनार्दन सर्वदुःखानि रक्षांसि क्षयं नय च सत्वरं प्राच्यां रक्ष प्रतीच्यां च दक्षिणोत्तरयोस्तथा रक्षां कुरुतु सर्वत्र नृसिंहस्य स्वजगणैः। श्रीमहावैष्णव रक्ष दुष्टान् हन हन फट् स्वाहा। ॐ सहस्रादित्यसङ्काशं सहस्रवदनं परं सहस्रादो सहस्रारं प्रपद्येऽहं सुदर्शनं हरस्तं हारकेयूर मुकुटाङ्गन्धभूषणं भूषणोद्भासिताङ्गं च प्रपद्येऽहं सुदर्शनं सहस्राकारं सहितं मन्त्रं जपतां शत्रुनिग्रहं सर्वदोषस्थहन्तारं प्रपद्येऽहं सुदर्शनं रणत्किङ्केन जालेन रक्षसघ्नं महाद्भुतं व्याप्तकेशं विरूपाक्षं प्रपद्येऽहं सुदर्शनं हुङ्कारं भैरवं भीमं प्रपन्नार्तिहरं प्रभुं धनधान्यप्रदातारं प्रपद्येऽहं सुदर्शनं फट्कारन्तनिर्देशं महामन्त्रेण संयुतं शिवं प्रसन्नं वक्त्रं च प्रपद्येऽहं सुदर्शनम्। एते षड्भिः स्तुतो देवो भगवान् श्रीसुदर्शनः रक्षां करोतु सर्वत्र सर्वत्र विजयी भवेत्। सर्वस्मिन् वैष्णवे धर्मे प्रीतिं वर्धयतां सदा सर्वविघ्नान् समद्दोषान् विनाशायतु सत्वरम्। ब्रह्मादिदेवमुनिवन्दितपादपद्मं चक्रादिषोडशभुजं ज्वलनं प्रकाशं नानाविधाभरणभूषितचारुगात्रं चक्रादिदेवमनिशं हृदि भावयामि। शङ्खं चक्रं गदाब्जे शरिमिमशितं यशाच्चापाशाङ्कशाब्जान् बिभ्राणं वज्रखेयं हलमुसललसत् कुण्डलमक्रदंष्ट्रं ज्वालाकेशं त्रिनेत्रं ज्वलदलनिभं हारकेयूरभूधं ध्याये षट्कोणसंस्थितसकलरिपु जनप्राणसंहारचक्रम्। ॐ नमो भगवते महासुदर्शनाय महोग्राय महाचक्राय महामन्त्र महावीर महातेजो भयङ्कराय सर्वदुष्टभयङ्कराय शत्रून् ग्रस ग्रस भक्ष भक्ष परमन्त्रान् ग्रस ग्रस भक्ष भक्ष परतन्त्रान् ग्रस ग्रस भक्ष भक्ष परविद्यां ग्रस ग्रस भक्ष भक्ष दैत्यान् ग्रस ग्रस। भक्ष भक्ष परशक्तिं ग्रस ग्रस भक्ष भक्ष मूढान् ग्रहान् ग्रस ग्रस भक्ष भक्ष दैत्यदानवराक्षसान् ग्रस ग्रस भक्ष भक्ष गन्धर्वयक्षभूतप्रेतपिशाचान् ब्रह्मराक्षसादीन् ग्रहान् ग्रस ग्रस भक्ष भक्ष दह दह मर्दय मर्दय छिन्दी छिन्दी भिन्दी भिन्दी खादय खादय कालय कालय कुरु कुरु हुं फट् स्वाहा। श्रीचक्राय सुदर्शनाय स्वाहा। भूम्यां चरन्तरिक्षे च पार्श्वतः पृष्ठतोऽग्रतः रक्षां करोतु भगवान् विश्वरूपी जनार्दनः। यथा विष्णु स्मृते सद्यसंक्षययान्ति पातकं तथैव सकलं दुःखं प्रशाम्यतु सुदर्शनः। इदं वरमं पवित्रं वै सर्वथा भयनाशनं सर्वाभीष्टप्रदं सद्य सर्वरोगनिवारणं सर्वरोगनिवारणम्। ॐ नम इति। ॐ नमो भगवते भो भो सुदर्शन दुष्टदारिद्र्यं दुरितं हन हन जहि जहि पापं मथ मथ मम आरोग्यं कुरु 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 ठः ठः ह्रीं ह्रीं ह्रूं ह्रूं ॐ सहस्रार हुं फट् स्वाहा। ॐ त्रैलोक्याभयकर्ता त्वमाज्ञापय जनार्दन सर्वदुःखानि रक्षांसि क्षयं नय च सत्वरं प्राच्यां रक्ष प्रतीच्यां च दक्षिणोत्तरयोस्तथा रक्षां कुरुतु सर्वत्र नृसिंहस्य स्वजगणैः। श्रीमहावैष्णव रक्ष दुष्टान् हन हन फट् स्वाहा। ॐ सहस्रादित्यसङ्काशं सहस्रवदनं परं सहस्रादो सहस्रारं प्रपद्येऽहं सुदर्शनं हरस्तं हारकेयूर मुकुटाङ्गन्धभूषणं भूषणोद्भासिताङ्गं च प्रपद्येऽहं सुदर्शनं सहस्राकारं सहितं मन्त्रं जपतां शत्रुनिग्रहं सर्वदोषस्थहन्तारं प्रपद्येऽहं सुदर्शनं रणत्किङ्केन जालेन रक्षसघ्नं महाद्भुतं व्याप्तकेशं विरूपाक्षं प्रपद्येऽहं सुदर्शनं हुङ्कारं भैरवं भीमं प्रपन्नार्तिहरं प्रभुं धनधान्यप्रदातारं प्रपद्येऽहं सुदर्शनं फट्कारन्तनिर्देशं महामन्त्रेण संयुतं शिवं प्रसन्नं वक्त्रं च प्रपद्येऽहं सुदर्शनम्। एते षड्भिः स्तुतो देवो भगवान् श्रीसुदर्शनः रक्षां करोतु सर्वत्र सर्वत्र विजये भवेत्। सर्वस्मिन् वैष्णवे धर्मे प्रीतिं वर्धयतां सदा सर्वविघ्नान् समद्दोषान् विनाशायतु सत्वरम्। ब्रह्मादिदेवमुनिवन्दितपादपद्मं चक्रादिषोडशभुजं ज्वलनं प्रकाशं नानाविधाभरणभूषितचारुगात्रं चक्रादिदेवमनिशं हृदि भावयामि। शङ्खं चक्रं गदाब्जे शरिमिमशितं यशाच्चापाशाङ्कशाब्जान् बिभ्राणं वज्रखेयं हलमुसललसत् कुण्डलमक्रदंष्ट्रं ज्वालाकेशं त्रिनेत्रं। ज्वलदलनिभं हारकेयूरभूधं ध्याये षट्कोणसंस्थितसकलरिपु जनप्राणसंहारचक्रम्। ॐ नमो भगवते महासुदर्शनाय महोग्राय महाचक्राय महामन्त्र महावीर महातेजो भयङ्कराय सर्वदुष्टभयङ्कराय शत्रून् ग्रसग्रस भक्ष भक्ष परमन्त्रान् ग्रसग्रस भक्ष भक्ष परतन्त्रान् ग्रसग्रस भक्ष भक्ष परविद्यां ग्रसग्रस भक्ष भक्ष दैत्यान् ग्रसग्रस भक्ष भक्ष परशक्तिं ग्रसग्रस भक्ष भक्ष मूढान् ग्रहान् ग्रसग्रस भक्ष भक्ष दैत्यदानवराक्षसान् ग्रसग्रस भक्ष भक्ष गन्धर्वयक्षभूतप्रेतपिशाचान् ब्रह्मराक्षसादीन् ग्रहान् ग्रसग्रस भक्ष भक्ष दह दह मर्दय मर्दय छिन्दी छिन्दी भिन्दी भिन्दी खादय खादय कालय कालय कुरु कुरु हुं फट् स्वाहा। श्रीचक्राय सुदर्शनाय स्वाहा। भूम्यां चरन्तरिक्षे च पार्श्वतः पृष्ठतोऽग्रतः रक्षां करोतु भगवान् विश्वरूपी जनार्दनः। यथा विष्णो स्मृते सद्यसंक्षययान्ति पातकं तथैव सकलं दुःखं प्रशाम्यतु सुदर्शनः। इदं वरमं पवित्रं वै सर्वथा भयनाशनं सर्वाभीष्टप्रदं सद्य सर्वरोगनिवारणं सर्वरोगनिवारणम्। ॐ नमः इति।